विश्वस्य धारिणी नारायणात् ब्रह्मा जायते नारायणादिन्द्रो जायते नारायणादिन्द्रो जायते नारायणात् प्रजापतयः प्रजायन्ते नारायणात्मादशादित्या रुद्रावसवः सर्वाणि च छन्दागुंसि नारायणादिन्द्रसमुत्पद्यन्ते नारायणाः प्रवर्तन्ते नारायणे प्रलीयन्ते अधरित्यो नारायणः यश्च नारायणः स्वयश्च नारायणः आनश्च नारायणः यश्च नारायणः ऊर्ध्वश्च नारायणः अधश्च नारायणः अन्तर्बहिश्च नारायणः नारायण एवेदगो सर्वो यद्धूतं यच्च भव्यम् विश्वलिङ्गो निरञ्जनो निर्विकल्पो निराख्यानः शुद्धो देवयो नारायणः द्वितीयोऽस्ति कश्चित् एवं वेदा विष्णुरेव भवति स विष्णुरेव भवति ओमित्यग्रे व्याहरे योगमयि पश्चात् नारायणायेति वरिष्ठादो ओमित्येकाक्षरम् नम इति द्वे अक्षरे नारायणायेति पञ्चाक्षराणि एतद्वै नारायणस्याष्टाक्षरम् फलम् यो हरे नारायणस्याष्टाक्षरम् परमध्येति बब्रवः सर्वमायुधेति प्राजापत्ययो नायस्पोषम् पत्यौ मृतत्वमश्नुते ततो मृतत्वमश्नुत इति स्वाहा यदेवम् वेद सत्यगानन्दम् ब्रह्मपुरुषम् प्रणवस्वरूपम् अकारौ इति अनेकथा समफलप्तदेततोभिति यत्त्वानुच्यते योगी जन्मसंसारबन्धः ॐ नमो नारायणायेति मन्त्रोपासकः वैकुण्ठभुवनलोकम् गमिष्यति ॐ तदिदं परं पुण्डरीकं विज्ञानघनम् तस्मात्तदयात्मात्रौ ब्रह्मण्योऽधिरहे पुत्रो ब्रह्मण्यो मधुसूदनो सर्वभूतस्थमेकौ नारायणौ कारणरूपमकार परब्रह्मो स्वाहा धर्मशो यो धीरे आदरभीयो नो रात्रिकृतं पापं नाशयति सायमधीयानो दिवसकृतं पापौ नाशयति आद्यं दिनमाधित्याभिमुखो धीयानः पादकोपपादकाः प्रमुच्यते